येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। श्रौत्राणं टीचनैर्गम्यं महर्षिपुरहर्षितं कौस्तुभ्यमानोक्तगुणावकर्पितरितराम्। तत्र प्रकरणस्य स्वादुमि इति सूत्रम् अस्माभिः चर्चितं ह्यः। स्वादु अर्थेषु कृञः नमुल् स्यात् एककर्तृकयोः पूर्वकाले इति उक्तम्। स्वादु इत्यर्थे तत्र उक्तविषयः उक्तः। स्वादु इत्यर्थे ये शब्दाः भवन्ति तेषु उपपदेषु समानकर्तृक पूर्वकालिक क्रियावाचक कृञ्धातोः नमुल् प्रत्ययः भवति इति उक्तम्। तत्र तेन सह अपरः विषयः अपि उक्तः। साधु शब्दस्य मान्तत्वं निपात्यते इत्यपि उक्तम्। साधु शब्दस्य मान्तत्वमपि निपातितं स्वादुम इति। तत्र अस्वादीं स्वादीं कृत्वा भुङ्क्ते इत्यर्थे तत्र किम् उक्तं? स्वादुं कारं भुङ्क्ते इति उक्तम्। तावत्पर्यन्तं वयं चर्चां कृतवन्तः। अस्वाद्वीं स्वाद्वीं कृत्वा भुङ्क्ते तदर्थं स्वादुं कारम् इति प्रयोगः भवति। तदनन्तरं तस्मिन्नेव अर्थे अन्येपि उपपदानि भवन्ति। सम्पन्नशब्दः अस्ति, लवणशब्दः अस्ति। एतत् सर्वं तस्मिन्नेव अर्थे प्रयुज्यते। स्वादुशब्दस्य अर्थग्रहणेन सम्पन्न इति शब्दः भवति चेत् उपपदं भवति चेत् सम्पन्नकारम् इति रूपं भवति। तस्मिन्नेव अर्थे लवणशब्दस्य प्रयोगः भवति चेत् स्वादु इत्यस्य पर्यायवाची लवणशब्दः, तस्मात् नमुल् प्रत्ययः भवति चेत् लवणङ्कारं भुङ्क्ते इत्यपि प्रयोगः भवति। तर्हि सम्पन्नं कारं भुङ्क्ते, लवणं कारं भुङ्क्ते इत्यादि प्रयोगाः भवन्ति। सम्पन्नलवणशब्दौ स्वादुपर्यायौ इति उक्तम्। तत्र स्वादु इत्यस्य पर्यायशब्दः अस्ति इति उक्तम्। वासरूपेण वासरूपो स्त्रियाम् इति वयं जानीमः। असरूपप्रत्ययः भवति चेत् तत्र विकल्पेन भवति इति अस्ति। तदाधारेण तत्र क्त्वा प्रत्ययः अपि भवति। स्वादुं कृत्वा भुङ्क्ते इति अस्ति। असरूपप्रत्ययानां विकल्पः अपवाद असरूपः अपवादप्रत्ययः विकल्पेन भवति इति अस्ति। तद्वयम् उत्कृतन्तप्रकरणस्य आरम्भे पठितवन्तः। वासरूपो स्त्रियाम् इति। तदाधारेण तत्र किं भवति? तत्र क्त्वा प्रत्ययः अपि भवितुम् अर्हति यदा नमुल् इत्यस्य स्थाने। तर्हि तत्र एतदपि भवति। किं? स्वादुं कृत्वा भुङ्क्ते इत्यपि प्रयोगः भवति। स्वादुं कृत्वा भुङ्क्ते इत्यपि प्रयोगः भवति इति एतावत्पर्यन्तं तस्य चर्चा अस्ति। एतद् सूत्रमत्र समाप्तम्। इदानीं कश्चन अन्यः प्रयोगः, तत्र विशिष्टप्रयोगाः बहवः सन्ति। तत्र एकः प्रयोगः अस्ति। तत्र किम्? अन्यथैवं कथमित्थंसु सिद्ध अप्रयोगात् इति अस्ति सूत्रम्। सूत्रमस्ति एकवारम्। अन्यथैवं कथमित्थंसु सिद्ध अप्रयोगात् इति सूत्रम्। तत्र अन्यथा एवं कथम इत्थं सु इति तत्र शब्दाः भवन्ति। अन्यथा कथम एवं इत्थं सु इति तत्र शब्दाः भवन्ति। तत् समासः अन्यथा च एवं च कथं च इत्थं च
सु च तेषाम् इतरेतरद्वियोगद्वन्द्वः अन्यथैव कथमित्थम् इति अस्ति। तेषु सिद्धः अप्रयोगः यस्य सः इति सिद्धाप्रयोगः। अन्यथैवं कथमित्थं सु इति सप्तमी बहुवचनं, सिद्धाप्रयोगः इति प्रथमा एकवचनं चेतिति अव्ययम्। सिद्धाप्रयोगः इत्युक्ते तस्य आशयः एवं तात्पर्यम् एवमस्ति, यदा यस्य तत्र कृञ् धातोः विषयः अस्ति, कृञ् इति अनुवर्तते, नमुल् प्रत्ययविधायकं सूत्रम्। तर्हि कृञ् धातुः अस्ति, कृञ् धातोः प्रयोगे कृतेपि तस्य अर्थस्य प्रतीतिः न भवति। तादृशप्रयोगः सिद्धाप्रयोगः इत्युच्यते। अर्थात् धातोः प्रयोगः भवति, परन्तु धातोः प्रयोगेण कस्यचित् धातोः अर्थस्य प्रतीतिः तत्र न भवति। इति यत्र भवति तादृशप्रयोगः सिद्धाप्रयोगः इति उच्यते। व्यर्थः अस्ति तत्र, तस्य प्रयोगेण विशेषार्थः न भवति, तस्य धातोः प्रयोगेण विना अपि सः अर्थः तु तत्र भवत्येव। तादृशप्रयोगाः भवन्ति कुत्रचित्, तस्मिन् विषये उच्यते। प्रयोगेण वयम् अवगन्तुं शक्नुमः। तर्हि तत्र एवमस्ति, सूत्रार्थः एवमस्ति, अन्यथादिषु उपपदेषु कृञः नमुल् प्रत्ययः भवति इति सूत्रार्थः। सिद्धाप्रयोगश्चेत् करोतेः भवति, अर्थात् करोतेः सिद्धाप्रयोगः चेत् कृञ् धातोः प्रयोगेण विशेषार्थः नास्ति चेत्, तस्य प्रयोगेण विशेषः कोऽपि नास्ति चेत् इत्यर्थः। अन्यथादिषु, अन्यथा एवं कथम इत्थं सु इत्यादि उपपदेषु कृञः कृञ् धातोः नमुल् प्रत्ययः भवति, परन्तु स कृञ् धातोः प्रयोगेण विशेषार्थः यदि न भवति चेत् इत्यर्थः। सिद्धाप्रयोगश्चेत् करोतेः इति। तत्र कथं पुनरसौ सिद्धाप्रयोगः इति प्रश्नः। तस्य उत्तरमस्ति, निरर्थकत्वात् न प्रयोगमर्हति इति। तस्य व्याख्या एवमस्ति, निरर्थकत्वात्, तस्य प्रयोगेण विशेषार्थः न भवति, निरर्थकत्वात् न प्रयोगमर्हति, तस्य प्रयोगस्य आवश्यकता नास्ति, परन्तु तत् प्रयुज्यते लोके, एवमेव प्रयुज्यते। तदेव आचार्यः काशिकाकारः कथं वदति पश्यतु, निरर्थकत्वात् न प्रयोगमर्हति, एवमेव प्रयुज्यते, तस्य वस्तुतः कोऽपि अर्थः नास्ति, तथापि प्रयुज्यते लोके, एवं प्रयोगः अस्ति लोके, तादृशप्रयोगाः दृष्टाः आचार्येण, तस्मात् तत्र तस्मिन् विषये उक्तम्। तत्र पश्यतु, तस्य एवमस्ति, व्यर्थत्वात् प्रयोगानर्ह इत्यर्थः इति। व्यर्थत्वात् प्रयोगानर्ह इत्युक्तः इति उक्तम् अत्र। व्यर्थत्वात् धातोः प्रयोगेण प्रयोगः अस्ति चेदपि प्रयोगः नास्ति चेदपि तत्र कोऽपि अन्तरः भेदः नास्ति, तस्मात् व्यर्थः इति प्रयोगानर्ह इति स्थितिः भवति। तत्र अर्थविवक्षा नास्ति इति कृत्वा नमुल् प्रत्ययस्य केवलं नमुल् प्रत्ययस्य साधुत्वं तदर्थमेव तत्र एतस्य प्रयोगः भवति। उदाहरणाय तत्र एवम् उक्तम्, अन्यथाकारं भुङ्क्ते इति प्रयोगः। अन्यथाकारं भुङ्क्ते, पश्यतु अत्र अन्यथाकारम् इति अस्ति। एवं कारं, कथं कारम्, इत्थं कारम् इति पश्यतु, एतत् भुङ्क्ते इति वयं क्रियापदं योजयामः। तर्हि अन्यथाकारं भुङ्क्ते, अन्यथाकारं भुङ्क्ते इति तत्र वस्तुतः किमस्ति, अन्यथा भुङ्क्ते इत्येव अर्थः अस्ति। अन्यथाकारं भुङ्क्ते इत्यनेन कोऽपि अन्यथा भुङ्क्ते इत्येव अन्यथाकारं भुङ्क्ते, तत्र कृञ् धातोः प्रयोगेण तस्य कोऽपि विशेष अर्थः तत्र नास्ति, कोऽपि अर्थः नास्ति। अन्यथाकारं भुङ्क्ते, अन्यथा भुङ्क्ते इत्येव अर्थः। एवंकारं भुङ्क्ते इति अपरः प्रयोगः। एवंकारं भुङ्क्ते इति तत्रापि एवमस्ति,
तत्र अन्यथाकारं भुङ्क्ते कृ धातोः तस्मात् नमुल् प्रत्ययः भूत्वा तत्र एवम् अर्थः भवति, कारम् इति भवति। कारम् इति वयं पूर्वं दृष्टवन्तः, प्रक्रियायाः आवश्यकता नास्ति। कृ धातु तस्मात् सिद्धा प्रयोगः भवति, अर्थात कृ धातु अन्यथा इति शब्दः, तस्मात् कृ धातु तस्मात् नमुल् प्रत्ययः, एतत् सर्वं कृत्वा नमुल् प्रत्ययादिकं कृत्वा तत्र कारम् अन्यथा कारम् इति प्रयोगः भवति। अन्यथा कारम् इति प्रयोगात् पूर्वं किमस्ति? अन्यथा भुङ्क्ते इति अस्ति, अन्यथा भुङ्क्ते इति अस्ति। तर्हि अन्यथा भुङ्क्ते इत्यस्मात् कोऽपि भेदः नास्ति, अन्यथा कारं भुङ्क्ते इत्युक्ते समानार्थः एव। तर्हि कृञ् धातोः तत्र सिद्धा प्रयोगः अस्ति। कृ धातोः अन्यथैवं कथम् इत्थं सु सिद्धा प्रयोगस्य तत्र सिद्धा प्रयोगः, तस्मात् नमुल् भूत्वा अन्यथा कारम् इति प्रयोगः भवति। तत्र मकारान्त कृम्नेचन्तः इति अव्ययसंज्ञा भवति, सुप् लुक् भवति, अन्यथा कारम् इति प्रयोगः। कृ धातोः अम् निक्तस्ति, तेन कारणेन तत्र वृद्धिः भवति, कृ भवति, तस्य वृद्धिः भवति चेत् कार्य इति भवति, कार्य अं कारम् इति भवति। एवमेव एवं कारं भुङ्क्ते, एवं भुङ्क्ते एव एवं कारं भुङ्क्ते। कथं कारं भुङ्क्ते, कथं भुङ्क्ते इत्येव कथं कारं भुङ्क्ते, इत्थं कारं भुङ्क्ते, इत्थं भुङ्क्ते इत्येव इत्थं कारं भुङ्क्ते इति अस्ति। एवं तत्र अन्यथा एवं कथम् इत्थम् एतेषां प्रयोगे तत्र सिद्धा प्रयोगश्चेतिति अस्ति, तदाधारेण एवमेव प्रयोगाः भवन्ति। तत्र पश्यतु, सिद्धे इति किमर्थम् इति प्रश्नः। सिद्धा प्रयोगः इति किमर्थं प्रयोगः, तस्य कः लाभः? यदि अर्थे भेदः भवति तर्हि न भवति, तत्र नमुल् न भवति, सिद्धा प्रयोगः चेदेव भवति। पश्यतु, तत्र शिरः अन्यथा कृत्वा भुङ्क्ते, तत्र अन्यथा इत्यनेन कृ धातुः अस्ति, तत्र प्रयोगे भेदः अस्ति। तत्र अर्थः शिरः अन्यथा भुङ्क्ते इति शिरः अन्यथा कृत्वा भुङ्क्ते इत्यनयोः मध्ये भेदः अस्ति अर्थे। कारणं शिरः अन्यथा कृत्वा भुङ्क्ते, तत्र किमस्ति? शिरः कुत्रचित् अन्यत् पार्श्वं अन्यस्मिन् पार्श्वे स्थापयित्वा किञ्चित् इतस्ततः कृत्वा भोजनं करोति इत्यर्थः। तत्र कृत्वा इत्यस्य अर्थः अस्ति, तत्र प्रयोगः नास्ति, सिद्धा प्रयोगः तत्र नास्ति, तस्मात् तत्र नमुल् न भवति, तस्मात् त्वा भवति, तस्मात् शिरो अन्यथा कृत्वा भुङ्क्ते इति प्रयोगः भवति। इति सिद्धा प्रयोगस्य पदस्य प्रयोजनं तत्र प्रतिपादितम् अस्ति। एवं तत्र विवरणम् अस्ति। तत्र पुनः पश्यामः, वयम् अग्रे गच्छामः। तत्र एवं प्रयोगः अस्ति, सिद्धा प्रयोगः इति एतद् विवरणं तावत् इदानीम् एतस्य विवरणं तावत् समाप्तम्। एतादृश अन्य कानिचन सूत्राणि अपि इतोपि सन्ति। तर्हि एषः प्रयोगः कश्चन विशिष्टः प्रयोगः भाषायां, सिद्धा प्रयोगः इति तदुक्तं। तदुक्त्वा वयं पुनः अग्रे अग्रे गच्छामः। एतदनन्तरम् अग्रिममस्ति तत्र यथा तथयोः असूया प्रतिवचने इति सूत्रं। तदपि एतादृशं किञ्चित् विशिष्टम् अर्थं तत्र बोधयति। यथा तथयोरसूया प्रतिवचने इति अग्रिमं सूत्रम्। प्रकरणम् एतदेव अस्मिन्नेव प्रकरणे अस्ति, तृतीयाध्यायस्य चतुर्थपादे यथा तथयोः इति अस्ति। यथा च तथा च तयोः इतरेतरयोगद्वन्द्वः, यथा तथयोः इति। असूयया प्रतिवचनम्, असूय प्रतिवचनम्, असूयया प्रतिवचनम्, असूया तेन सह प्रतिवचनमपि, असूयया सह यदा प्रतिवचनं करोति, असूयया प्रतिवचनम्, असूया प्रतिवचनं तस्मिन् इति असूया प्रतिवचने इति सप्तमी तत्र एकवचनं। तृतीया तत्पुरुषः। तत्र किञ्चित् अनुवृत्तिः अस्ति।
कर्मण्याक्रोशे कृञः खमुञ् इति सूत्रात् कृञः इति अनुवर्तते। पूर्वं वयं दृष्टवन्तः कर्मण्याक्रोशे कृञः खमुञ् इति कृञः इति अनुवर्तते। पूर्वसूत्रात् सिद्धाप्रयोगः इति अनुवर्तते, चेत् इति अनुवर्तते, पुनः नमुल् इति अनुवर्तते, स्वादुमि नमुल् इति एतेषां सर्वेषां कृत् इति अस्ति, एतेषाम् अनुवृत्तिः अस्ति। नमुल् इति चेत् सिद्धाप्रयोगः कृञः, अन्य सर्वं यथा पूर्वं प्रत्ययः परश्च अद्युदात्तश्च धातोः इति। यथा तथा शब्दयोः उपपदयोः इति अस्ति। अत्र उपपदमस्ति यथा अथवा यथा अनन्तरं तथा, अनन्तरं तत्र उपपदयोः कृञः नमुल् प्रत्ययः भवति असूया प्रतिवचने गम्यमाने इति अस्ति। असूया प्रतिवचने गम्यमाने, असूयया सह किमपि रिप्लै करोति, प्रतिवचनं करोति, उत्तरं ददाति, किमपि एवं कथयति, तत्र असूया अपि भवति, तत्र सिद्धाप्रयोगः अपि भवति, उभयमपि भवति। असूया प्रतिवचनमपि भवति, सिद्धाप्रयोगः अपि भवति। एतद्द्वयं यत्र भवति तत्र इति तत्र आशयः तस्य। सिद्धाप्रयोगे इत्येव तत्र उक्तमस्ति। तत्र पश्यतु, तत्र उदाहरणेन किञ्चित् वयं स्पष्टं कर्तुं प्रयत्नं कुर्मः। तत्र एवमस्ति, कृञः कृञ्सिद्धाप्रयोग इत्येव असूयया प्रतिवचने इति तस्य विवरणं दत्तमस्ति भवतां पुस्तके। तद् यदा अहं प्रतिपादितवान्, पश्यतु, कृञः सिद्धाप्रयोग इत्येव असूयया प्रतिवचने इत्यपि उक्तम्। असूया गुणेषु दोषारोपः असूया इति अस्ति, गुणेषु दोषारोपः असूया इति अस्ति। तर्हि असूया यत्र भवति तत्र तादृश असूयया प्रतिवचनं करोति। तत्र यथाकारम् अहं भोक्ष्ये तथाकारं भोक्ष्ये किं तव अनेन इति एकं वाक्यं, तत्र एकं प्रतिवचनमस्ति। केनापि पृष्टं, कश्चन भोजनं कुर्वन् अस्ति, तद्दृष्ट्वा अपरः कश्चन तं पृच्छति, भवान् कथं भोजनं करोति इति प्रश्नः। तस्य उत्तरं सः वदति, तस्य कोपः अपि भवति, द्वेषः किञ्चित् एवं कृत्वा सः इरिटेटिंग सः वदति, यथाकारम् अहं भोक्ष्ये तथाकारं भोक्ष्ये किं तव अनेन, अहं यदिच्छामि यावत् यथा इच्छामि अहं तथा भोजनं करोमि, भवते तेन किं भवति इति प्रश्नः। तादृशप्रयोगः तत्र यथा तथा इति अस्ति। पश्यतु, यथा शब्दात् कृञ् धातु, तथा शब्दात् कृञ् धातु, यथाकारम् अहं भोक्ष्ये तथाकारं भोक्ष्ये किं तव अनेन। इदानीं कथं भवति, असूया प्रतिवचनं तु अस्ति एव, तद्वयं तत्र शब्दादेव अवगन्तुं शक्नुमः। यथाकारं यदा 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 इच्छति तदा अहं खादामि, तेन भवतः किम् इति, यथाकारं भोक्ष्ये अथवा तथाकारं भोक्ष्ये अथवा तेन किं तव इति प्रश्नः। एतद् वाक्यद्वयमपि कर्तुं शक्नुमः। यथाकारं भोक्ष्ये किं तव अनेन, तथाकारं भोक्ष्ये किं तव अनेन, एतत् उभयमपि कर्तुं शक्यते। अत्र यथा तथा इति शब्दपूर्वक कृ धातुः अस्ति। तत्र तस्मात् कृ धातोः यथा तथयोः असूया प्रतिवचने इति सूत्रेण नमुल् प्रत्ययः भूत्वा तत्र यथाकारं तथाकारम् इति रूपसिद्धिः भवति। रूपस्य विशेषतया वक्तव्यं नास्ति, कारणं भवन्तः जानन्ति, कृ धातोः नमुल् भवति चेत् कारम् इति एतत् ह्यः अपि वयम् एतदेव दृष्टवन्तः। यदा घमुञ्इव अत्र नमुल् भवति, एतदेव अस्ति, तत्र विशेषतया किमपि वक्तव्यं नास्ति। विशेषः एवमस्ति, अत्र असूया प्रतिवचनमस्ति, सिद्धाप्रयोगः अस्ति। सिद्धाप्रयोगः कथमस्ति, यथा भोक्ष्ये किं तव अनेन, यथा अहं भोक्ष्ये किं तव अनेन, तथा अहं भोक्ष्ये किं तव अनेन इति कृ धातोः प्रयोगं यदि प्रयोगः यदि नास्ति चेदपि तत्र अर्थे भेदः नास्ति। अर्थात् कृ इत्यस्य प्रयोगः अप्रयोगः, अनर्हः प्रयोगः, तस्य आवश्यकता नास्ति। तस्विनापि सः अर्थः एव अस्ति, अर्थे भेदः नास्ति। तस्मात् कृ धातोः प्रयोगः सिद्धाप्रयोगः अस्ति अत्र। तदेव कृञ् सिद्धाप्रयोग इत्येव इति उक्तम्। तत्र उदाहरणे यथाकारम् अहं भोक्ष्ये किं तव अनेन, तथाकारम् अहं भोक्ष्ये किं तव अनेन इत्यत्र कृ धातोः प्रयोगेण
विशेष अर्थः नास्ति। यथा अहं भोक्ष्ये किं तव अनेन, तथा अहं भोक्ष्ये किं तव अनेन इति प्रयोगात् कोऽपि अर्थः तत्र व्यर्थत्वात् निष्फलत्वात् इति अस्ति। अत्र निष्फलमस्ति, तस्य प्रयोगः। तस्मात् तत्र किं भवति, नमुल् प्रत्ययः भूत्वा तत्र यथाकारं तथाकारम् इति भवति। यथानन्तरं कृ कर्तृकरणे कृता बहुलम् इति तत्र समासः उक्तः अस्ति। तत्र न एतस्य उक्तम् अस्ति असूया प्रतिवचनम्। अस्तु, तावदेव तस्मिन् विषये वक्तव्यमस्ति। एतावद् विवरणं तत्र अस्ति। यथाकारमहं भोक्ष्ये किं तव अनेन इति अत्रापि सामान्यविवरणमेव अस्ति। तदा वयम् अग्रे गच्छामः। अग्रिमं सूत्रमस्ति कर्मणि दृशिविदोः साकल्ये इति। कर्मणि दृशिविदोः साकल्ये इति अग्रिमं सूत्रम्। तस्मिन् सूत्रे किमस्ति इति वयं पश्यामः। कर्मणि दृशिविदोः साकल्ये इति त्रिपदं सूत्रम्। अत्र पश्यामः एकक्षणम्। एतदस्ति सूत्रम्। त्रिपदं सूत्रं कर्मणि इति सप्तमी एकवचनं, दृशिविदोः इति अस्ति। दृशिश्च विद् च, दृश धातु, दृशिश्च विद् च दृशिविदौ इति अस्ति। तयोः इति दृशिविदोः इति अस्ति। दृशिश्च तत्र दृशिश्च विद् च दृशिविद् दृशिविदोः इति धातु। साकल्ये इति सप्तमी एकवचनं। साकल्ये इति सप्तमी एकवचनं। तत्र पश्यामः, नमुल् इति अनुवर्तते। नमुल् विधायकं सूत्रमस्ति। नमुल् प्रत्यय विधायकं सूत्रं कृञ्जधातु। तत्र किमस्ति इति तत्र उच्यते। कर्मणि उपपदे नमुल् स्यात् इति उक्तम्। कर्मणि उपपदे साकल्यविशिष्टे अर्थे। साकल्यविशिष्टे अर्थे इत्युक्ते सकलता, पूर्णता, संपूर्णता इत्यर्थः। साकल्ये इत्युक्ते संपूर्णतया इत्यर्थः। साकल्यम् इति सकलता इति अर्थः गम्यमाने सति समानकर्तृकयोः तत्र पूर्वकालवृत्ति दृशधातोः अथवा विदधातोः नमुल् प्रत्ययः स्यात् इति अस्ति। कर्मणि उपपदे नमुल् स्यात् इति उक्तं। तत्र इत्युक्ते कर्मणि उपपदे साकल्यविशिष्टे अर्थे दृशिविदोः धातोः नमुल् प्रत्ययः भवति इति। तत्र एवमस्ति। तत्र कश्चन विशेषार्थः अस्ति। एतत् सर्वं भाषायाः प्रयोगः। एतादृशप्रयोगाः भवन्ति लोके। तान् प्रयोगान् आचार्यः चित्वा तस्य व्याकरणं दर्शयति। तत्र पश्यतु कथमस्ति इति। एकं वाक्यमस्ति, कन्यादर्शं वरयति इति अस्ति। कन्यादर्शं वरयति। तत्र कन्यादर्शं वरयति इत्युक्ते सर्वाः कन्याः इत्यर्थः। कन्यादर्शम् इत्युक्ते साकल्यम् अर्थः अस्ति। कन्यादर्शम् इत्युक्ते तस्य अर्थः अस्ति याः याः कन्याः पश्यति ताः ताः इत्यर्थः। कन्यादर्शम् इत्युक्ते कन्यादर्शम् इति शब्दस्य कन्या शब्दः तस्मात् साकल्ये अर्थे तत्र दृशधातोः प्रयोगः भवति। दृशधातोः प्रयोगः भवति। कन्यादर्शं वरयति इति अस्ति। तत्र वर ईप्सायाम् इति वरयति। वरयति इत्युक्ते चाहता है, इच्छति इत्यर्थः। वर ईप्सायाम् इति अस्ति।
अर्थात कोऽपि कश्चन याः याः कन्याः पश्यति ताः ताः कन्याः इच्छति इति कन्यादर्शं वरयति इति प्रयोगः। तत्र दृश्यधातोः प्रयोगः समानकर्तृकयोः पूर्वकालः इति तस्मिन् अर्थे अस्ति दृश्यधातोः प्रयोगः। परन्तु दृश्यधातोः प्रयोगस्य अपरः अर्थः अपि अस्ति साकल्यम् इत्यर्थः अपि तत्र साकल्यार्थे एव अस्ति। पश्यति इति अर्थः तु अस्ति एव, परन्तु साकल्यार्थः सकलता पूर्णता इत्यर्थः अपि अस्ति। वरयति इति उत्तरकालिका क्रिया अस्ति। तर्हि पूर्वकालिका क्रिया अस्ति दृश्यधातु। दृश्यधातु पूर्वकालिका क्रिया अस्ति। धातु सर्वाः कन्याः पश्यति, सर्वाः कन्याः दृष्ट्वा तत्र ताः ताः साकल्यार्थः तत्र भवति। सर्वाः कन्याः इति अस्ति, साकल्यार्थः अपि तत्र अस्ति। तर्हि साकल्यार्थः अस्ति, पूर्वकालिका क्रिया अस्ति, दृश्यधातु। तर्हि तत्र कन्या इति शब्दात् तत्र किं भवति, तत्र कन्याः इति तत्र कन्यादर्शम् इति तत्र कन्याः इति कर्म अस्ति। याः याः कन्याः पश्यति ताः ताः कन्याः वरयति इति कर्मणि उपपदमस्ति। तर्हि कर्मणि उपपदमस्ति, साकल्यविशिष्ट अर्थः अस्ति, दृश्यधातुः अस्ति। तर्हि दृश्यधातोः नमुल् प्रत्ययः भवति इति अस्ति। तत्र नमुल् प्रत्ययः भवति इति अस्ति। एवं भवति चेत् तत्र कर्मणि बहुवचनमस्ति, कर्मणि बहुवचनमस्ति, तत्र द्वितीया बहुवचनमस्ति कन्या। कन्या इति अस्ति, पश्य, कन्या इति अस्ति, शस इति प्रत्ययः, तदनन्तरं दृश्यधातु, दृश्यधातु भवति, दृश्यधातोः अनेन सूत्रेण कर्मणि दृशिवितोः साकल्ये इति सूत्रेण तत्र नमुल् प्रत्ययः भवति चेत् नमुल् प्रत्ययस्य अनुबन्धलोपे अम् इति अवशिष्यते इति प्रक्रिया। इदानीं भवन्तः ज्ञातवन्तः दृश्यधातोः अम् भवति, दृश्यधातोः अम् भवति चेत् उगन्धलघुपथस्य इति गुणः भवति। गुणः भवति चेत् किं भवति, दर् दश दृ इति दर् इति भवति, दर्श अम्, दर्शम् इति भवति। कन्या इत्यस्य शस्लोपः, शस्लोपः दर् शम्, दर्शम् इति भवति। मिलित्वा कन्या समासः भवति। कन्या इत्यनेन कन्यादर्शम् इति भवति, कन्यादर्शम् इति तत्र भवति। कन्यादर्शम्, कन्यादर्शम् इति याः याः कन्याः पश्यति इत्यर्थः। कन्यादर्शम् इत्यस्य कन्यादर्शम्, याः याः कन्याः पश्यति ताः ताः कन्याः वरयति इति कन्यादर्शं वरयति इत्यस्य अर्थः, विशेषः प्रयोगः। एवमेव अपरः प्रयोगः अस्ति, ब्राह्मणवेदं भोजयति। ब्राह्मणवेदं भोजयति इत्युक्ते तस्य अर्थः विदधातु। यं यं ब्राह्मणं जानाति लभते विचारयति वा तं सर्वं भोजयति इत्यर्थः। ब्राह्मणवेदं भोजयति, तत्रापि एवमेव साकल्यार्थः। यं यं ब्राह्मणं जानाति अथवा लभते अथवा विचारयति तं सर्वं भोजयति इत्यर्थः। तत्रापि साकल्यम् अर्थः अस्ति, तत्रापि साकल्यार्थः अस्ति, साकल्यार्थः अस्ति। एवमेवं तत्र साकल्यार्थः अस्ति, कर्म अस्ति, ब्राह्मणम् इति कर्म अस्ति, कर्मणि उपपदम् अस्ति, विदधातुः अस्ति। तर्हि विदधातोः तत्र अम् प्रत्ययः भवति। विद ब्राह्मण इति तु अस्ति एव, तत्र
तत्र भोजयति इति द्वितीय इति क्रिया। भुज पालन अभ्यवहारयोः इति धातु। भुज पालनाभ्यवहारयोः इत्यस्य ण्यन्तरूपमस्ति भोजयति। सा उत्तरकालिकी क्रिया। विदधातु पूर्वकालिकी क्रिया। तत्र विदधातु त्रिषु अर्थेषु विदधातोः प्रयोगः अस्ति। विदज्ञाने, विदललाभे, विदविचारणे इति सर्वविदधातोः प्रयोगे भी एतद् भवति। विदधातोः ज्ञानार्थे जानाति, विदधातोः लाभार्थे लभते, विदधातोः विचारणे विचारयति इति त्रयाणामपि विदधातूनां प्रयोगे अयं नियमः अस्ति। तस्मादेव उदाहरणे तत्र ब्राह्मणं जानाति अथवा लभते अथवा विचारयति तं सर्वं भोजयति इति पुस्तके दत्तम्। अर्थात त्रयाणामपि धातूनां प्रयोगे विदधातूनां प्रयोगे एवं भवति इत्यर्थः। तत्र विदधातोः अं भवति। विद अं पुगन्धलघुपथस्य इति लघुपथगुणः वेद इति भवति। प्रथमं तु विद इति भवति। विद अम इति भवति। तत्र गुणः भवति चेत् वेद वेदम् इति भवति। वेदम् इति भवति। ब्राह्मणशब्देन सह समासः भवति। ब्राह्मणवेदम् इति भवति। ब्राह्मणवेदम् इति भवति। ब्राह्मणशब्देन सह समासः भवति। प्रथमं तु ब्राह्मण अं विद अं इति भवति समासः। यदा कन्यासस् इव ब्राह्मण अं विद नमुल् इति भवति। नमुल् इत्यस्य अं। तर्हि ब्राह्मण अं विद अं समासः भवति चेत् तत्र एवं भवति। इतोपि एकः विदधातुः अस्ति, तस्य तु प्रयोगे न भवति। किं? विदसत्तायाम् इति एकः धातुः अस्ति। विदसत्तायाम् इति धातुः अस्ति। तस्य प्रयोगे एतत् न भवति। अयं नमुल् प्रत्ययः न भवति। किमर्थम् इत्युक्ते तत्र विदसत्तायाम् इति धातोः विद धातुः अस्ति, अकर्मकधातुः अस्ति। अकर्मकधातुः अस्ति। अकर्मकधातुः अस्ति इति कृत्वा तस्य प्रयोगे तु अयं विषयः न इत्यपि ज्ञातव्यम् अस्माभिः। तत्र विदसत्तायाम् इति धातुः अस्ति, तस्य प्रयोगे एतत् न भवति। जानाति, तत्र पश्यतु, जानाति लभते विचारयति वेति, सत्तायाः विद्यते ज्ञाने वेत्ति विन्ते विचारणे इति। विन्दते विन्दति प्राप्तौ शनुकूलक्लश श्वेतं क्रमात् इति प्राप्तं। तत्र सप्तार्थकस्य विधेरिः न ग्रहणम् इति पश्यतु। अत्र बालमनोरमायाम् अस्ति यत् मया उक्तं। तत्र सप्तार्थकस्य विधेः इह न ग्रहणं। किमर्थं न ग्रहणम्? अकर्मकत्वाद् इति भावः। तत्र अकर्मकमस्ति। कारण सूत्रे तु कर्मणि उपपदे इति तु अस्ति एव। कर्मणि उपपदे इति अस्ति। अकर्मकधातुः अस्ति चेत् कर्म न भवति। तस्मात् तत्र विदसत्तायाम् इत्यत्र यः धातुः तस्मिन् अर्थे अस्ति, तस्य तु प्रयोगे एवं न भवति इति अस्माभिः ज्ञातव्यम्। एतावदस्ति तस्य विवरणं। विशिष्टः प्रयोगः। यं यं ब्राह्मणं जानाति लभते तर्हि एवं कर्मणि दृशिवितोः साकल्ये इति सूत्रम्। कर्मण्युपपदे नमुल् स्यात्, कन्यादर्शं वरयति, सर्वाः कन्याः इत्यर्थः। ब्राह्मणवेदं भोजयति, यं यं ब्राह्मणं जानाति लभते विचारयति वा तं सर्वं भोजयति इत्यर्थः। एतावत् तस्य विवरणमस्ति। इदानीं वयम् अग्रे गच्छामः। अग्रिमं सूत्रं यावति विन्दजीवोः इति सूत्रम्। यावति विन्दजीवोः इति अस्ति। यावति विन्दजीवोः, यावति विन्दश्च जीवश्च
तयोः इतरेतरयोगद्वन्द्वः विन्दजीवौ इति अस्ति। यावति विन्दजीवोः इति यावत् इति शब्दः तस्य सप्तमी एकवचनं यावति विन्दधातु अनन्तरं जीव इति द्वयमस्ति। विन्दधातु अनन्तरं जीवधातोः नमुल् प्रत्ययः भवति। नमुल् प्रत्ययविधायकं सूत्रं कर्मणि इति तु अस्ति। कर्मणि उपपदे इति अस्ति। कर्मणि दृशिविदोः साकल्ये इति अनुवर्तते। नमुल् इति अनुवर्तते। कृत् इति अस्ति। यावत् शब्दः यदि उपपदे भवति, यावत् इति शब्दः उपपदे भवति, विन्दते अनन्तरं जीवतेश्च नमुल् प्रत्ययः भवति इति अस्ति। यावत् शब्दः यदि उपपदरूपेण भवति तर्हि तस्मात् परस्य विन्दधातु अनन्तरं जीवधातु कर्मणि उपपदे। कर्मणि उपपदे तत्र किं भवति? विन्दधातोः जीवधातोः नमुल् प्रत्ययः भवति। यावत् शब्दः कर्मरूपेण भवति, कर्मणि यावत् शब्दस्य कर्मरूपेण तत्र भवति विन्दधातु। विन्दधातोः प्रयोगेण तत्र एकस्यैव विन्दधातोः ग्रहणं भवति। तत्र विदुललाभे इति धातोः ग्रहणम् अस्ति। अन्यविधधातूनां प्रयोगः अर्थात् नास्ति। सुदादि विधधातु तस्यैव नुम् भवति, अन्येषां न भवति। तस्मात् तत्र विधधातु इत्युक्ते तत्र विन्दधातु इत्युक्ते तुदादिगणे पठित विदुल लाभे इति धातु तत्र अस्ति। तुदादिगणस्थ विदुल लाभे इति धातोः ग्रहणम् अत्र कृतमस्ति। विन्दते इति अस्ति तत्र, तस्यैव तथा ग्रहणमस्ति। जीवधातोः प्रयोगे अपि एवं भवति। जीवधातोः प्रयोगः जीवप्राणधारणे इति धातुः। जीवधातु कथमस्ति? धातुर्थः जीवप्राणधारणे इति धातु। जीवप्राणधारणे इति धातोः प्रयोगे तर्हि विदुललाभे जीवप्राणधारणे इति द्वयोः धातोः विषयः एषः। तत्र एवमस्ति। पश्यतु उदाहरणम्। अत्र तु अर्थः तु दत्तः, तदस्माभिः दृष्टः। तस्य विवरणं पश्यामः, उदाहरणं पश्यामः। यावद् वेदं भुङ्क्ते, यावद् वेदं भुङ्क्ते तस्य अर्थः एवमस्ति। यावद् वेदं भुङ्क्ते इत्यस्य अर्थः एवं भवति, यावद् लभते, यावद् लभ्यते तावद् भुङ्क्ते इत्यर्थः। तदेव यावद् वेदं भुङ्क्ते इत्यस्य प्रयोगविशेषः। एतत् सर्वं वस्तुतः भाषायाः प्रयोगवैशिष्ट्यं, विशेषप्रयोगः। यावद् वेदं भुङ्क्ते इत्युक्ते तस्य अर्थः एवमस्ति, यावद् लभते तावदित्यर्थः। अपरं प्रयोगं पश्यतु। यावज्जीवमधीते, यावज्जीवमधीते इत्युक्ते कः अर्थः भवति तत्र? यावत् जीवति तावत् अधीते, अध्ययनं करोति इत्यर्थः। यावत् जीवति तावत् किं करोति? अधीते इत्यर्थः। तावत्पर्यन्तम् अध्ययनं करोति, यावत् जीवति तावत्पर्यन्तम् अध्ययनं करोति इत्यर्थः। यावज्जीवम् अधीते इति अस्ति। तर्हि द्वयोः अपि प्रयोगः अस्ति। विदधातोः प्रयोगः अपि अस्ति उदाहरणे, अनन्तरं तत्र जीवधातोः अपि प्रयोगः अस्ति। तत्र एवमस्ति, यावत् इति पूर्वकविदधातुः अस्ति। यावत् पूर्वकविदधातोः
तत्र अनेन सूत्रेण नमुल् प्रत्ययः भवति। अनेन सूत्रेण नमुल् प्रत्ययः भवति। तर्हि किं भवति? यावत् एवमस्ति, यावत् इति अस्ति। तदनन्तरं विदधातु भवति। विदधातोः नमुल्य भवति। एवमस्ति, यावत् विद अम, यथा पूर्वं तत्र अन्य सर्वं याव यावत् विदधातोः गुणः भवति चेत् वेद अं वेदम् इति भवति। वेदम् इति भवति। तदेव यावत्, एवमेव यावत् जीवम् इत्यपि द्रष्टव्यम् अस्माभिः। यावद् वेदमिव यावत् जीवम् अधीते इत्यपि एवमेव प्रयोगः। तत्र किं भवति? यावत् जीवम् इत्यत्र तत्रापि यावद् इति स्थाने तत्र उपपदसमासादिकं भूत्वा तत्र यावद् वेदम् इति भवति। तत्र चस्त्वं भवति, यावद् इति भवति। यावत् जीवम् अधीते इत्यत्रापि तत्र चुत्वं भवति, शुत्वं भवति। यावत् जीव इति तकारस्य दकारः जस्त्वं भवति, तस्य पुनः शुत्वं भवति, जकारः भवति। तर्हि यावत् जीवम् इति भवति। यावत् तत्र यावत् अनन्तरं जीवम् इति अस्ति खलु। तर्हि तत्र प्रथमं दकारः भवति, एवं दकारः भवति, यावद् इति भवति। तदनन्तरं जीवम् इति भवति। तदनन्तरं स्तुत्वं भवति दकारस्य, स्तुत्वं भवति चेत् जकारः भवति। तर्हि किं भवति? एवं भवति, यावज्जीवम् इति प्रयोगः। दकारस्य स्थाने जकारे यावज्जीवम् इति प्रयोगः भवति। एतावत् तस्य उदाहरणमस्ति। एतस्य एतावदेव विवरणमस्ति। यावति विन्दजीवोः इति सूत्रं। तत्र यावद् वेदं भुङ्क्ते, यावद् लभते तावदित्यर्थः। यावत् जीवमधीते, यावत् जीवति तावदधीते इत्यर्थः। अग्रिमं चर्मोदरयोः पूरेः इति अग्रिमं सूत्रम्। चर्मोदरयोः पूरेः। चर्मोदरयोः पूरेः इत्यस्य एवं पश्यामः वयं, तस्य कः अर्थः? चर्मोदरयोः पूरेः, चर्म च उदरं च, चर्म च उदरं च तयोः द्वन्द्वः तत्र चर्मोदरे, तयोः इति चर्मोदरयोः इति सप्तमी। चर्म उदरयोः इति सप्तमी द्विवचनं। पूरेः इति पञ्चमी एकवचनं। पूरि इति धातु, पूरि इति अस्ति। तत्र एवमस्ति, प्र धातु अस्ति मूलतः, प्र इति धातु अस्ति। प्र धातोः णिच् भवति। प्र धातोः णिच् भवति चेत् उदोष्ट्यपूर्वस्य इति एकं सूत्रमस्ति। तेन सूत्रेण ऋकारस्य स्थाने उकारादेशः भवति। दर्शय, मूलतः धातु अस्ति प्र इति धातु, दीर्घ अस्ति। मम हस्ते तस्य वर्णः नास्ति इति कृत्वा अहं प्र इत्येव लिखामि। दीर्घः अस्ति, प्र इति अस्ति। प्र इति धातु अस्ति। प्र धातोः उदोष्ट्यपूर्वस्य इति ऋकारस्य स्थाने तत्र किं भवति? उकारादेशः भवति, रपरः भवति। रपरः भवति चेत् तस्मात् किं भवति? उ र इति भवति, णिच्। अनन्तरं तत्र र, तत्र हलि इति सूत्रमस्ति। इदं सूत्रमपि पूर्वम् उक्तं। हलि इति सूत्रेण तत्र दीर्घः भवति, पू इति भवति।
पूरि इति भवति। पृ धातोः निचि पूरि इति भवति निजन्तशब्दः। पृ इति धातु, पृ धातोः निच् भवति चेत् पूरि इति भवति। तस्यैव सप्तमी बहुवचनमस्ति। एतदस्ति पूरेः इति तत्र एतदस्ति पूरेः इति पश्यतु। पञ्चमी एकवचनं पूरेः अर्थात् पूरि इति भवति, तस्य पञ्चमी एकवचनं भवति पूरेः इति। अर्थात् पृ धातोः निचि निचन्त पृ इत्यस्य रूपम् अस्ति पूरेः इति। प्रत्ययः परश्च आद्युदात्तश्च धातोः इत्यादि यथा पूर्वं भवति। कर्मोदरयोः कर्मणोः उपपतयोः अर्थात् तत्र उपकर्मणि उपपते किं कर्म भवति तत्र? एकं तु चर्मशब्दः कर्मरूपेण भवति, अन्यथा उदरशब्दः कर्मरूपेण भवति। कर्मणि उपपते इति उक्तम्। अर्थात् चर्मोदरयोः कर्मणोः उपपतयोः इत्यर्थः। कर्मणि भवति, कर्म उपपदे भवति, परन्तु कोऽपि शब्दः कः शब्दः भवति कर्मरूपेण? एकं तु चर्मशब्दः, अन्यथा उदरशब्दः। एतद् उपपदरूपेण भवति। चर्म उदरयोः इति अस्ति। कर्मणोः पूर्यतेः नमुल् प्रत्ययः भवति। पूर्यतेः नमुल् प्रत्ययः भवति। पूरि इति धातोः नमुल् प्रत्ययः भवति। तत्र प्रपालनपूरणयोः इति धातुः अस्ति। मूलधातुः किमस्ति? प्र धातु। इतः पूर्वम् अस्माभिः दृष्टं, तेन कारणेनैव अहं तस्य विवरणं न कृतम्। प्र इत्युक्ते पालनपूरणयोः इति धातुः अस्ति। प्रपालनपूरणयोः इति धातोः डिचि एवं निर्देशः पूरि। तर्हि चर्मोदरयोः कर्मणोः उपपदयोः पूर्यतेः नमुल् प्रत्ययः भवति। इत्युक्ते कः अर्थः? चर्मपूरं स्तृणाति इति अर्थः। पूर्णचर्म तस्य आस्तरणं करोति इति अर्थः। यदा किमपि स्तृञ्जधातु आच्छादने, स्तृञ्जधातोः कः अर्थः? आच्छादने इत्यर्थः। यदा पूर्णचर्म आच्छाद्य किमपि स्थापयति, ढकता है, कमपि एवं भवति। किमपि वस्त्रविशेषं वा किमपि स्वीकृत्य यदा पूर्णरूपेण तत्र आच्छादनं करोति इत्यर्थे पूर्णचर्म अर्थात् कुत्रचित् यदा शीतकालः भवति, शीतकालः भवति चेत् तादृशं किमपि वस्त्रं स्वीकृत्य आच्छादनं करोति, तर्हि चर्मणः कुत्रापि भागः बहिः न भवति, पूर्णं तत्र एतद् भवति। तदेव तत्र चर्मपूरं स्तृणाति इति प्रयोगः। तत्र कथं भवति? चर्मन् इति भवति। चर्मन् अम् पूरि, चर्मन् अम् इति भवति। प्रक्रिया कथं भवति? चर्मन्, चर्मन् इति कर्मणि अस्ति, कर्मणि अस्ति इति कृत्वा अम् प्रत्ययः द्वितीया एकवचनस्य, तदनन्तरं पूरि, तदनन्तरं नमुल्। पूरि इत्यस्मात् एवं भवति। पूरि तदनन्तरम् अम् इति अवस्था अस्ति, एवम् अस्ति। किं किं भवति तत्र? चर्मन् इत्यस्य अत्र अम् इति नमुल् प्रत्ययः आगतः, अनुबन्धलोपः, निचः चर्मन् अम्। इदानीं समासः भवति, उपपदसमासः। उपपदसमासः भवति चेत् तत्र अम् इत्यस्य लोपः भवति, अम् इत्यस्य लोपः भवति, अम् इत्यस्य लोपः भवति, समासः भवति चेत् तदनन्तरं नलोपप्रातिपदिकान्तस्य इति नकारस्यापि लोपः भवति, तर्हि चर्म इति भवति। पूरि अम् इत्यस्य निलोपः, नेरनिटि इति निलोपः भवति, तर्हि पूर अम् पूरम्, पूरम् इति चर्मपूरम् इति। कृन्मेजन्तः इति सूत्रं स्मरणीयं। कृन्मेजन्तः मान्तः भवति चेत् तत्र अव्ययसंज्ञा भवति, सुप्रत्ययस्य लोपः भवति। चर्मपूरम् इति प्रयोगः भवति। नेरनि सर्वसूत्राणि पूर्वम् आगतानि इति कृत्वा विस्तरेण वक्तव्यं नास्ति।
नेरनिटि इति सूत्रेण तत्र इकारस्य लोपः भवति पूरि इत्यस्मात् पूर इति भवति पूर प्लस अम् पूरम् इति चर्मपूरम् इति भवति चर्मपूरं स्तृणाति एवमेव अपरप्रयोगः उदरशब्दः यदि उपपदरूपेण भवति तर्हि किं भवति उदरपूरं भुङ्क्ते उदरपूरं भुङ्क्ते उदरं पूर्णं खादति इत्यर्थः पूर्णोदरं खादति ईषदपि स्थानं रिक्तं न स्थापयति इत्यर्थः पूर्णम् उदरपूरं भुङ्क्ते इति प्रयोगः भुजपालनाभ्यवहारयोः इति धातु जानीमः भुङ्क्ते प्रधातु अत्रापि प्रधातु उदर अम् पूरि नमुल् इति भवति अन्य सर्वं यथा पूर्वम् अन्य सर्वं चर्मन् इत्यस्य स्थाने उदर इति शब्दः करणीयः तावदेव तर्हि उदरपूरम् इति भवति उदर अम् पूरि अम् समासः भवति सुबोधातु प्रातिपदिकयोः द्वितीयलोपः भवति विभक्ति प्रत्ययस्य उदर पूरि अम् नेरनिटि इति सूत्रेण इकारस्य लोपः भवति तर्हि उदरपूर अम् उदरपूरम् इति तत्र प्रयोगः उदरपूरम् इति अस्ति तावदेव तस्य विवरणम् अस्ति पश्यतु चर्मोदरयोः पूरेः इति अस्ति अग्रिमं सूत्रमस्ति वर्षप्रमाण ऊलोपश्च अस्य अन्यतरस्याम् इति अग्रिमं सूत्रम् वर्षप्रमाण ऊलोपश्च अस्य अन्यतरस्याम् इति अस्ति वर्षप्रमाण ऊलोपः च अस्य अन्यतरस्याम् इति अस्ति तत्र वर्षस्य प्रमाणं वर्षप्रमाणं तस्मिन् इति वर्षप्रमाणे इति अस्ति सप्तमी एकवचनं तत्र वर्षप्रमाणे इति सन्धि अस्ति तत्र वर्षप्रमाण ऊलोप इति सन्धि विग्रहः क्रियते वर्षप्रमाणे ऊलोपः च अस्य अन्यतरस्याम् इति वैकल्पिकं सूत्रं नमुल् प्रत्यय विधायकं सूत्रं नमुल् प्रत्यय विधायकं सूत्रं पूरेः इति अनुवर्तते कर्मणि इति अनुवर्तते नमुल् इति अनुवर्तते कृत् इति अनुवर्तते कर्मणि उपपदे पूरि धातोः नमुल् प्रत्ययः भवति इति सामान्यार्थः तेन सह धातोः ऊकारस्य विकल्पेन लोपः भवति इत्यपि उक्तम् तस्मिन् अर्थे गम्यमाने प्रकृति प्रत्यय समुदायस्य वर्षप्रमाणे अर्थे वर्षप्रमाणं नाम किमस्ति वर्षस्य प्रमाणं वर्षप्रमाणं वर्ष भवति खलु वृष्टि तस्य प्रमाणं कियत् भवति वृष्टि इति वर्षप्रमाणं दर्शयति पुरातनकालस्य सम्प्रदायः यदा तत्र पुरातनकाले कश्चन प्रयोगः गोष्पदपूरम् इति प्रयोगः गोष्पदपूरं वृष्टो देवः यदा गावः गच्छन्ति तेषां घुर स्थापनेन तत्र कश्चन गर्तः भवति लघु लघु गर्तः भवति यदा मृत्तिकायां गावः गच्छन्ति तासां खुरः भूमौ स्थापयति चेत् तत्र लघु लघु गर्तः भवति तं गर्तं वर्षेण पूर्णं जलं भवति तावत् इत्युक्ते अल्पवृष्टिः इत्यर्थः तदेव गोष्पदपूरं वृष्टिः गोष्पदपूरं वृष्टिः इत्यस्य आशयः अल्पवृष्टि इति अस्ति वृष्टेः न्यूनतां दर्शयति तावदेव अस्ति इत्यर्थः परं गोष्पदमिति कियत् भवति तस्य गुरः स्थापयति चेत् गुरः स्थापनेन अल्पः गर्तः भवति तत् पूरयति जलम् इत्युक्ते अल्पवृष्टि अधिकवृष्टिः नास्ति इत्यर्थः तर्हि पश्यतु गोष्पदपूरं वृष्टो देवः इति तत्र प्रयोगः भवति तर्हि वर्षस्य प्रमाणम् अत्र दर्शयति इयत्ता प्रमाणम् इत्युक्ते इयत्ता गम्यते तत्र समुदायेन गोष्पदप्रं
गोष्पदपूरं वृष्टो देवः इत्यपि प्रयोगः भवति। वैकल्पिकनियमः एषः, वैकल्पिकनियमः एषः। अन्यथा गोष्पदप्रं वृष्टो देवः इत्यपि भवति। गोष्पदपूरं वृष्टो देवः इत्यपि पश्यतु, कर्मणि उपपदे पूरे पूरेः नमुल् स्यात्, ऊकारस्य लोपश्च वा समुदायेन वर्षप्रमाणे गम्ये। अत्र नमुल् प्रत्ययः अपि भवति, ऊकारस्य लोपः अपि भवति। कथं भवति इति पश्यामः। गोष्पद शब्दः अस्ति। गोष्पद शब्दः कर्मणि, गोष्पद इति शब्दः, तस्मात् अं प्रत्ययः द्वितीय एकवचनस्य, तदनन्तरं पूरि इति तत्पूर्वम् अस्माभिः दृष्टम् अस्ति, तेन विशेषतया वक्तव्यं नास्ति। अनेन सूत्रेण नमुल् प्रत्ययः पश्यतु। इदानीं किं किमस्ति? अं प्रत्ययस्य लोपः भवति। गोष्पद पूरि इत्यस्मात् नेरनिटि इति सूत्रेण इकारस्य लोपः भवति। अनेनैव सूत्रेण विकल्पेन तत्र किं भवति? ऊकारस्य लोपः भवति। तर्हि ऊकारस्य लोपः भवति चेत् प, इकारस्य लोपः भवति चेत् र, एवं भवति। प्र प्लस अम्, राइट, मिलित्वा किं भवति? गोष्पदप्रम् इति एकं रूपं भवति। तदेव गोष्पदप्रं वृष्टो देवः इति, तावत्पर्यन्तम् इन्द्रः वृष्टिं दत्तवान् इत्यर्थः गोष्पदप्रम् इति। यदि तत् नास्ति तर्हि गोष्पद इति भवति, ऊकारस्य लोपः न भवति। ऊकारस्य लोपः न भवति चेत् पू र इति भवति, इकारस्य लोपः तु भवत्येव, अनन्तरम् अम् इति भवति। तर्हि गोष्पदपूरम् इति भवति। गोष्पदपूरम् इति प्रयोगः भवति। इति द्विधा प्रयोगः अत्र दत्तः अस्ति। पश्यतु, गोष्पदपूरं वृष्टो देवः इत्यपि एकः प्रयोगः अस्ति, गोष्पदप्रं वृष्टो देवः तत्र एवम् अस्ति। तत्र कश्चन प्रश्नः, अस्य इति किं सूत्रे? अस्य इति किम् इत्युक्ते तत्र एवमस्ति, उपपदस्य मा भूत् इत्यर्थे अस्य इति दत्तमस्ति। प्रकृतसूत्रेण प्रकृतसूत्रे अस्य इति शब्दस्य प्रयोजनम् एवमस्ति, पूरि इति धातोः एव ऊकारस्य लोपः भवतु, न तु उपपदे विद्यमानस्य ऊकारस्य लोपः न भवेत् इत्यर्थः। तदर्थमेव तत्र किमस्ति, तत्र अस्य इति दत्तमस्ति। अस्य इति पूरेः इत्यस्य ऊकारस्यैव लोपः भवति। उपपदे यदि ऊकारः अस्ति तस्य ऊकारस्य लोपः न भवेत् इति दर्शयितुं तत्र दत्तं। कारणं पश्यतु, अत्र मूषिकाबिलप्रम् इति एकः प्रयोगः। मूषिकाबिलप्रम्, वृष्टिः अभवत्। कियत्पर्यन्तं? मूषकाणां बिलानि भवन्ति तावत्पर्यन्तं, तत् पूर्णं जातं, तावत्पर्यन्तं वृष्टिः अभवत्। तदर्थमेव मूषिकाबिलप्रम् इति प्रयोगः। एतत् सर्वं प्रयोगः। यदि तस्मादेव वयं सर्वदा वदामः, जनाः वदन्ति खलु संस्कृतं प्रयोगेन आसीत् भाषारूपेण इति। यदि भाषारूपेण प्रयोगः नास्ति, किम् एते सर्वे साहित्यप्रयोगाः भवन्ति वा? एतत् सर्वं सामान्यप्रयोगाः लोके प्रचलति। मूषिकाविलप्रम् इति प्रयोगः। कियद् वृष्टिः अस्ति? सरलतया वक्तुं शक्यते। कियद् वृष्टिः अभवत्? मूषिकाबिलप्रम् इत्युक्ते स्वल्पं, तावदेव। गोष्पदप्रम् किञ्चित् ईषत् इत्यर्थे प्रयोगः। तत्र एवमस्ति, मूषिकाबिलप्रम् इति तत्र प्रयोगे मू इति अस्ति। यदि अस्य इति प्रयोगेण पू इत्यस्य ऊकारस्य लोपः भवति। अन्यथा
मूषिक इति शब्दस्य ऊकारस्य अपि लोपः भवितुम् अर्हति स्म। तद् मा भवतु इति कृत्वा सूत्रे तदेव उपपदस्य मा भूत्, उपपदस्य मूषिक इत्यादीनाम् ऊकारस्य लोपः न भवेत् इति कृत्वा तत्र उकारस्य प्रयोगः कृतः। एतत् मूषिकाबिलप्रम् इति तस्य प्रत्युदाहरणं दत्तम्। एतावदेव वयम् अत्र तिष्ठामः इदानीं। शान्तिमन्त्रेण समापयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामय, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्ति।